श्रीगणेशाय नमः। अनन्तचतुर्दशी व्रतकथा। सूत उवाच। पुरा तु जाह्नवीतीरे धर्मो धर्मपराक्रमः जरासन्धवधार्थाय राजसूयमकल्पयत्। कृष्णेन सह धर्मोऽसौ भीमार्जुनसमन्वितः। यज्ञशालां प्रकुर्वीत नानारत्नोपशोभितां मुक्ताफलसमाकीर्णां महेन्द्रालयसन्निभां। यज्ञार्थं भूपतिं सर्वान् समानीय प्रयत्नतः। गान्धारीतनयो राजा चैकदा नृपनन्दनः दुर्योधन इति ख्यातः समागत्य मखालयम्। दृष्ट्वा दुर्योधनस्तत्र प्राङ्गणं जलसन्निभम्। ऊर्ध्वं कृत्वा तु वस्त्राणि तत्र गच्छन् शनैः शनैः। स्मितवक्त्रांश्च तं दृष्ट्वा द्रौपद्यादिवराङ्गनाः। दुर्योधनस्ततो गच्छन् जलमध्ये पपातः। पुनः सर्वे नृपाश्चैव ऋषयश्च तपोधनाः उपहासं च चक्रुस्ता द्रौपद्यादिसुलोचनाः। महाराजाधिराजोऽसौ महाक्रोधपरायणः विनिर्यातः स्वकं राष्ट्रं मातुलेन वृतो नृपः। तस्मिन् काले तु शकुनिः प्रोवाच मधुरं वचः। मुञ्च राजन्महारोषं पुरतः कार्यगौरवात्। गन्तुम् उत्तिष्ठ राजेन्द्र शत्रास् स्वसदनं प्रति। यथेत्युक्त्वा महाराजः समागत्य मखालयात्। निरागच्छ नृपाः सर्वे त्यक्त्वा यज्ञं स्वराष्ट्रकम्। दुर्योधनाराजभिश्च समागत्य गजाह्वयम्। आनीय पाण्डुपुत्रांस्तान् धर्मभीमार्जुनान् वरान्। द्यूतारम्भं कुरुस्वराज्यं प्राप्तवांस्ततः। द्यूतेनैव जिताः सर्वे पाण्डवाः वीतकल्मषः। ततोरण्यान्तरे गत्वा वर्तन्ते वनचारिणः। ततो वृत्तान्तमापन्नो भ्रातृभिः सह पाण्डवं। युधिष्ठिरं द्रष्टुमनाः कृष्णोगाज्जगदीश्वरः। सूत उवाच। अरण्ये वर्तमानास्ते पाण्डवाः दुःखकर्षिताः। कृष्णां दृष्ट्वा महात्मानं प्रणिपत्य यथाक्रमं। युधिष्ठिर उवाच। अहं दुःखी सञ्जातो भ्रातृभिः परिवारितः। कथं मुक्तिर्वदास्माकम् अनन्तात् दुःखसागरात्। कं देवं पूजयिष्यामि राज्यं प्राप्स्याम्यनुत्तमम्। अधुना किं व्रतं कृत्वा त्वत्प्रसादाद्विवर्धितम्। श्रीकृष्ण उवाच। अनन्तव्रतमस्त्येकं तीर्थावस्यात्मनुत्तमं। सर्वपापहरं नृणां स्त्रीणां चैव युधिष्ठिर। शुक्लपक्षे चतुर्दश्यां मासी भाद्रपदे भवेत्। तस्यानुष्ठानमात्रेण सर्वपापं व्यपोहति। युधिष्ठिर उवाच। कृष्ण कोऽयम् अनन्तेति प्रोच्यते यस्त्वया विभो। किं शेषनाग आहोस्विद् अनन्तस्तक्षकः स्मृतः। परमात्माथवानन्त उताहो ब्रह्म गीयते। एषोऽनन्तसंज्ञो वै तथ्यं मे ब्रूहि केशव। श्रीकृष्ण उवाच। अनन्त इत्यहं पार्थ मम रूपं निबोधय। आदित्यादिग्रहात्मासौ यः काल इति पठ्यते। कलाकाष्ठामुहूर्तादि दिवारात्रि शरीरवान्। पक्षमासर्तुवर्षाणि युगकालव्यवस्थया। योऽयं कालो मया ख्यातः सोऽनन्त इति कीर्त्यते। सोऽहं कृष्णोऽवतीर्णोऽत्र भूभारोत्तरणाय च दानवानां वधार्थाय
वसुदेवकुलोद्भवं मां विद्धि सततं पार्थ साधूनां पालनाय च अनादिमध्यनिधनं कृष्णं विष्णुं हरिं शिवं वैकुण्ठं भास्करं सोमं सर्वव्यापिनमीश्वरं विश्वरूपं महाबाहो योगिध्येयमनुत्तमं सर्वरूपम् अनन्तं च यस्मिन् निद्राश्चतुर्दश वसवो द्वादशादित्या रुद्रा एकादशास्मृताः सप्तर्षयः समुद्राश्च पर्वताः सरितो द्रुमाः नक्षत्राणि दिशो भूमिः पातालं भूर्भुवादिकं मा कुरुस्त्वात्र सन्देहं सोऽहं पार्थ न संशयः। युधिष्ठिर उवाच अनन्तव्रतमाहात्म्यं विधिं वेद विदाम्बर किं पुण्यं किं फलं चास्य किं दानं कस्य पूजनं केन चादौ पुराचीर्णं मर्त्येकेन प्रकाशितम् एवं सविस्तरं सर्वं ब्रूह्यन्नन्तव्रतं मम। श्रीकृष्ण उवाच आसीत् पुरा कृतयुगे सुमन्तुर्नाम वै द्विजः वसिष्ठगोत्रसम्भूतां सुरूपां च भृगुः सुतां दीक्षानाम्नीं चोपये मे वेदोक्तविधिना नृप तस्याः कालेन सञ्जाता दुहितानन्तलक्षणा शीला नाम्नि सुशीला सा वर्धते पितृवेश्मनि माता च तस्याः कालेन ज्वरदाहेन पीडिता विनष्टा सा नदीतो ये ययौ स्वर्गं पतिव्रता सुमन्तुस्तु ततोऽन्यां वै धर्मपुंसः सुतां पुनः उपये मे विधानेन दुःशीला नामतः दुःशीला कर्कशा चण्डी नित्यं कलहकारिणी स्वापि शीला पितुर्गेहे गृहार्चनपरा बभौ कुड्यस्तम्भबहिर्द्वार देहलीतोरणादिषु वर्णकैश्चित्रमकरोन्नीलपीतसितासितैः स्वस्तिकैः शङ्खपद्मैश्च भावयन्ती पुनः पुनः ततः काले बहुगते कौमारवशवर्तिनी एवं सा वर्धते शीला पितृवेश्मनि मङ्गला तां दृष्ट्वा चिन्तयामास वराननुगुणान् भुवि कस्मै देया मया कन्या विचार्येति सुदुःखितः एतस्मिन्नेव काले तु मुनिर्वेदविदाम्बरः कन्यार्थी चागतः श्रीमान् कौण्डिन्यो मुनिसत्तमः उवाच रूपसम्पन्नां त्वदीयां तनयां वृणे पिता ददौ द्विजेन्द्राय कौण्डिन्याय शुभे दिने गृह्योक्तविधिना पार्थ विवाहमकरोत्तदा मङ्गलाचारनिर्घोषं तत्र कुर्वन्ति योषितः ब्राह्मणाः स्वस्तिवचनं जयघोषं च वन्दिनः निर्वर्त्योद्वाहिकं सर्वं प्रोक्तवान् कर्कशां द्विजः सुमन्तुरुवाच किञ्चिद्दायादिकं देयं जामातुः पारितोषिकं तच्छ्रुत्वा कर्कशां क्रुद्धा प्रोत्सार्य गृहमण्डनं पेटके सुस्थिरं बद्ध्वा स्वगृहे गम्यतामिति उवाच वित्तं नैवास्ति गृहे पश्य यदि स्थितं तच्छ्रुत्वा विमना पार्थ संयतात्मा मुनिस्तदा भोज्या वसिष्ठचूर्णेन पाथेयं च चकारसा कौण्डिन्योऽपि विवाह्यैनां पथि गच्छन् शनैः शीलां सुमन्तोरादाय नवोढागो रथेन हि ददर्श यमुनां पुण्यां
तामुत्तीर्य तटे रथं संस्थाप्यावश्यकं कर्तुं गतः शिष्यान् नियुज्य वै मध्याह्ने भोज्यवेलायां ताम् उत्तीर्य सरित्तटे ददर्श शीलाशास्त्रीणां समूहरक्तवाससां चतुर्दश्याम् अर्चयन्तं भक्त्या देवं जनार्दनम् उपगम्य शनैः शीला पप्रच्छ स्त्रीकदम्बकम् आर्याः किमेतन्मे ब्रूत किन्नाम व्रतमीदृशं ता उचूर्योषितस्तान्तु शीलां शीलविभूषणाम् अनन्तव्रतमेतद्धि अनन्तस्त्वत्र पूज्यते शाब्रवीदहमप्येत् तत्करिष्ये व्रतमुत्तमं विधानं कीदृशं तत्र किं दानं कोत्र पूज्यते स्त्रिय ऊचुः शीले सदन्नप्रस्थस्य पुन्नाम्ना संस्कृतस्य च अर्धं विप्राय दातव्यम् अर्धमात्मनि भोजनं शक्त्या च दक्षिणां दद्यात् वित्तशाठ्यविवर्जितः कर्तव्यं च सरिस्तीरे कथां श्रुत्वा हरेरिमां शेषं कुशमयं कृत्वा वंशपात्रे निधाय च स्नात्वानन्तं समभ्यर्च्य मण्डले गन्धदीपकैः पुष्पैर्धूपैश्च नैवेद्यैर्नानापक्वान्नसंयुतैः तस्याग्रतो दृढं सूत्रं कुङ्कुमाक्तं सुदोरकं 14 ग्रन्थियुक्तं वामे करतले न्यसेत्। अनन्तधारणमन्त्रः अनन्तसंसारमहासमुद्रे मग्नं समभ्युद्धर वासुदेव अनन्तरूपे विनियोजयस्व ह्यनन्तसूत्राय नमो नमस्ते। अनन्तं च करे बद्ध्वा भोक्तव्यं स्वस्थमानसैः ध्यात्वा नारायणं देवम् अनन्तं विश्वरूपिणं भुक्त्वा चान्ते व्रजेद्वेश्म भद्रे प्रोक्तं व्रते तव। श्रीकृष्ण उवाच एवम् आकर्ण्य राजेन्द्र प्रहृष्टेनान्तरात्मना सापि चक्रे व्रतं शीला करे बद्धा सुदोरकं 14 ग्रन्थिसंयुक्तं वामे बाहौ यथोदितं पाथेयमर्धं विप्राय दत्त्वा भुक्त्वा स्वयं ततः पुनर्जगाम संहृष्टा गोरथेन स्वकं गृहं भर्त्रा सहैव शकुनः प्रत्ययस्तत्क्षणाद्भुत तेनानन्तव्रतेनास्य बभौ गोधनशुङ्कुलं गृहाश्रमं श्रियाजुष्टं धनधान्यसमन्वितम् आकुलं व्याकुलं रम्यं सर्वदातिथिपूजनं सापि माणिक्यकाञ्चीभिर्मुक्ताहारैर्विभूषिता दिव्याङ्गवस्त्रसञ्छन्ना सावित्री प्रतिमा भवेत् विचचार गृहे भर्तुः समीपे सुखरूपिणी कदाचिदुपविष्टाया दृष्टो बद्धः सुदोरक्तः शीलाया हस्तमूले तु भर्त्रा तस्या द्विजन्मना किमिदं दोरकं शीले मम वश्याय कल्पितं धृतं सुदोरकं त्वेतत् किं मां ब्रूहि तत्त्वत। शीलोवाच यस्य प्रसादात् सकला धनधान्यादिसम्पदः लभ्यन्ते मानवैश्चापि सोऽनन्तोऽयं मया धृतः। शीलायास्तद्वचः श्रुत्वा भर्त्रा तेन द्विजन्मनि श्रीमदान्धेन कौरव्य साक्षेपं त्रोटितस्तदा कोऽनन्त इति मूढेन
जल्पतापापकारिणा क्षिप्तो ज्वालाकुले वह्नौ हा हा कृत्वा प्रधावति शीला गृहीत्वा तत्सूत्रं क्षीरमध्ये समाक्षिपत् तेन कर्म विपाकेन सा श्रीस्तस्य क्षयं गता गोधनं तस्करैर्नीतं गृहं दग्धं धनं गतं यद्यथैवागतं गेहे तत्तथैव पुनर्गतं स्वजनैः कलहो नित्यं बन्धुविस्ताडनं तथा अनन्ताक्षेपदोषेण दारिद्र्यं पतितं गृहे न कश्चिद्वदते लोके तेन सार्धं युधिष्ठिर शरीरेणाति सन्तप्तो मनसाप्यति दुःखितः विषादं परमं प्राप्तः कौंडिन्यः प्राहतां प्रियां कौंडिन्य उवाच शीले ममेदमुत्पन्नं सहसा शोककारणं येनातिदुःखमस्माकं जातः सर्वधनक्षयः स्वजनैः कलहो गेहे कश्चिन्मां प्रभाषते शरीरे नित्यसन्तापः खेदश्चेतसि दारुणः जानासि दुर्नयः कोत्र किं कृत्वा सुकृतं भवेत् प्रत्युवाचाथ तं शीला सुशीला शीलमण्डना शीलोवाच प्रायोऽनन्तकृताक्षेप पापसम्भवजं फलं भविष्यति महाभाग तदर्थं यत्नमाचर एवमुक्तः स विप्रर्षिर्जगाम मनसा हरिं निर्वेदं निर्जगामाथ कौंडिन्यः प्रयतो वनं तपसे कृतसङ्कल्पो वायुभक्षो द्विजोत्तमः मनसा ध्यायमानं स क्व द्रक्ष्यामि च तं विभुं यस्य प्रसादात्तज्जातम् आक्षेपान्निधनं गतं धनादिकं ममातीव सुखदुःखप्रदायकम् एवं सञ्चिन्तयन् सोऽथ ब्रभ्राम गहने वने तत्रापश्यन् महाचूतं पुष्पितं फलितं द्रुमं वर्जितं पक्षिसङ्घातैः कीटकोटिसमावृतं तमपृच्छद्विजोऽनन्तः क्वचिद्दृष्टो महाद्रुमः ब्रूहि सौम्य ममातीव दुःखं चेतसि वर्तते सोऽब्रवीद्भगवानन्तः क्वचिद्दृष्टो मया द्विज एवं निराकृतस्तेन सञ्जगामाथ दुःखितः क्व द्रक्ष्यामिति गच्छन् स गां ददर्श स वत्सकां वनमध्ये प्रधावन्ति मितश्चेतश्च पाण्डव सोऽब्रवीद्धेनुके ब्रूहि यद्यनन्तस्त्वयेक्षितः गौरुवाचाथ कौंडिन्य नानन्तं वेद्म्यहं द्विज ततो व्रजन् ददर्शाग्रे वृषभं शाद्वले स्थितं दृष्ट्वा पप्रच्छ गोस्वामिन् अनन्तो वीक्षितस्त्वया वृषभस्तमुवाचेदं नानन्तो वीक्षितो मया ततो व्रजन् ददर्शाग्रे रम्यं पुष्करिणीद्वयम् अन्योन्यजलकल्लोलैर्वीचिपर्यन्तसङ्गतं छन्नं कमलकल्हारैः कुमुदोत्पल्लमण्डितं सेवितं भ्रमरैर्हंसैश्चकोरैः कोरण्डवैर्वकैः तेऽप्यापृच्छद्विजोऽनन्तो युवाभ्यां नोपलक्षितः उचतुस्ते पुष्करिण्यो नानन्तो वीक्षितो द्विज ततो व्रजन् ददर्शाग्रे गर्दभं कुञ्जरं तथा तमपृच्छद्विजोऽनन्तो भवद्भ्यां नोपलक्षितः एवं स पृच्छन्नष्टासस्तत्रैव निशशादः कौंडिन्यो विह्वलीभूतो निराशो जीविते नृप दीर्घमुष्णं च निःश्वस्य
पपात भुवि भारत। प्राप्य संज्ञामनन्तेति जल्पन्नुत्थाय सद्विजः। नूनं त्यक्ष्याम्यहं प्राणानिति संकल्प्य चेतसि। यावदुद्बन्धनं वृक्षं चक्रे तावद्युधिष्ठिर। कृपयानन्तदेवोऽपि प्रत्यक्षं समजायत। वृद्धब्राह्मणरूपेण इह एहित्युवाच तं। प्रगृह्य दक्षिणे पाणौ गुहायां प्रविवेशतम्। तां पुरीं दर्शयामास दिव्यनारीनरैर्युतां। यस्यां निविष्टमात्मानं दिव्यसिंहासने शुभे। पार्श्वेस्य शङ्खचक्राब्ज गदा गरुडशोभितं। दर्शयामास विप्राय विश्वरूपम् अनन्तकं। विभूतिमेतैश्चानन्तैरनन्तं भितेजसं। कौस्तुभेन विराजन्तं वनमालाविभूषितं। तं दृष्ट्वा देवदेवेशम् अनन्तमपराजितं। वन्दमानो जगादोच्चैर्जयशब्दपुरःसरं। पापोऽहं पापकर्माहं पापात्मा पापासंभवः। त्राहि मां पुण्डरीकाक्ष सर्वपापहरो भव। तच्छ्रुत्वानन्तदेवेश प्राह सुस्निग्धया गिरा। मा भैस्त्वं ब्रूहि विप्रेन्द्र यत्ते मनसि वर्तते। कौंडिन्य उवाच मया भूत्यवलिप्तेन त्रोटितो नन्ददोरकः। तेन पापविपाकेन भूमिर्मे प्रलयं गता। स्वजनैः कलहो गेहे न कश्चिन्मां प्रभासते। निर्वेदाद् गमितोरण्ये तव दर्शनकाङ्क्षया। कृपया देवदेवेश त्वयात्मा समदर्शितः। तस्य पापस्य मे शान्तिं कारुण्याद्वक्तुमर्हसि। श्रीकृष्ण उवाच तच्छ्रुत्वानन्तदेवेश उवाच द्विजसत्तम। भक्त्या सन्तोषितो देवः किं न दद्याद्युधिष्ठिर। अनन्त उवाच स्वगृहं गच्छ कौंडिन्य नो विलम्बं कुरु द्विज। चरानन्तव्रतं भक्त्या 9 वर्षाणि 5 च। सर्वपापाविशुद्धात्मा प्राप्स्यसे सिद्धिमुत्तमां। पुत्रपौत्रान् समुत्पाद्य भुक्त्वा भोगान्यथेप्सितान्। अन्ते मत्स्मरणं प्राप्य मामुपेष्यस्य संशयम्। अन्यच्च ते वरं दद्मि सर्वलोकोपकारकम्। इदमाख्यानकवरं शीलानन्तव्रतादिकं। करिष्यति नरो यस्तु कुर्वन् व्रतमिदं शुभं। शोचिरात् पापनिर्मुक्तः प्राप्नोति परमां गतिं। गच्छ विप्रगृहं शीघ्रं त्वया तेनागतो ह्यसि। कौंडिन्य उवाच स्वामिन् पृच्छामि ते ब्रूहि किञ्चित् कौतूहलं मया। अरण्ये भ्रमता दृष्टस्तद्वदस्व जगद्गुरो। कच्यूतवृक्षकस्तत्र कः गौको वृषभस्ततः। कमलोत्पलकल्हारैः शोभितं सुमनोहरं। मया दृष्टं मयारण्ये किं तत् पुष्करिणीद्वयं। कः खरः कुञ्जरः कोशौ को वृद्धोऽथ द्विजोत्तम। अनन्त उवाच सच्यूतवृक्षो विप्रोऽसौ वेदविद्याविशारदः। विद्या न दत्ता शिष्येभ्यस्तेनासौ तरुतां गतः। या गौर्वसुन्धरा दृष्टा पूर्वं सा बीजहारिणी। वृषो धर्मस्त्वया दृष्टः साद्वले सत्यमास्थितः। धर्माधर्मव्यवस्थानं तच्च पुष्करिणीद्वयम्। ब्राह्मण्यौ केचिदभ्यास्तां भगिन्यौ तत्
परस्परं धर्माधर्मादि यत्किञ्चित् तन्निवेदयतो मिथः विप्राय वेदविदुषे न दत्तं दुर्बलाय वै भिक्षा दत्ता न चार्थिभ्यस्तेन पापेन कर्मणा वीचिकल्लोलमालाभिर्गच्छतस्तु परस्परं खरः क्रोधस्तथा दृष्टः कुञ्जरो मद उच्यते ब्राह्मणो सावनन्तोऽहं गुहा संसारगह्वरम् इत्युक्त्वा देवदेवेशस्तत्रैवानन्तरधीयत स्वप्नप्राप्यं तु तद्दृष्ट्वा ततः स्वगृहमागतः कृत्वानन्तव्रतं सम्यक् 9 वर्षाणि 5 च भुक्त्वा सर्वमनन्तेन यथोक्तं पाण्डुनन्दन अन्ते मत्स्मरणं प्राप्य ततोऽनन्तपुरे द्विजः तथा त्वमपि राजर्षे कथां शृण्वन् व्रतं कुरु प्राप्स्यसि चिन्तितं सर्वम् अनन्तस्य वचो यथा यद्वच्चतुर्दशे वर्षे फलं प्राप्तं द्विजन्मना वर्षैकेन तदाप्नोषि कृत्वोपाख्यानकं व्रतम् एतत्ते कथितं भूप व्रतानाम् उत्तमं व्रतं यच्छ्रुत्वा सर्वपापेभ्यो मुच्यते नात्र संशयः तेऽपि पापविनिर्मुक्ताः प्राप्स्यति च हरेः पदम् संसारगह्वरगुहासु सुखं विभर्तुं वाञ्छन्ति ये कुरुकुलोद्भवशुद्धसत्त्वाः सम्पूज्य च त्रिभुवनेशमनन्तदेवं वध्नन्ति दक्षिणकरे वरदोरकं ते संसारगह्वरगुहासु सुखं विहर्तुं वाञ्छन्ति ये कुरुकुलोद्भवशुद्धसत्त्वाः सम्पूज्य च त्रिभुवनेशमनन्तदेवं वध्नन्ति दक्षिणकरे वरदोरकं ते इति अनन्तव्रतकथा सम्पूर्णम्।